सुमाहज्जा बमादाय शितशल्यां च सायकान् हनुमन्तमभिरेद्य जगामरणपण्डितः तस्मिन् स्थितसमयति जातहर्षे रणाय निर्गच्छति बाणबाणौ दिशश्च सर्वा कलुषा बभूवुः मृगाश्च रौद्रा बहुता विनेदुः समागतास्तत्र तु नागयक्षा महार्ष्य चक्रसराश्च सिद्धः नभः समावृत्य पक्षिसङ्गा विनेदुरुज्जै परमप्रहृष्टः आयान्तां चरजं दृष्ट्वा दूर्नमिन्द्रजितं कपिः विननादमहानादं व्यवर्तत च वेगवान् इन्द्रजित्तुरथं दिव्यमास्तिदश्चित्रकार्मुकः धनुर्विस्फारयामास तटिदूर्जितनिश्वनं ततसमेधावति तीक्ष्णवेगौ महाबलौ तौ रणर्विसिंहौ कपिश्च रक्षोद्दिपदेश्च पुत्रः सुरासुरेन्द्राविव भक्तवैरौ सतस्य वीरस्य महारथस्य धनुष्मदः संयदि सम्मदस्य शरप्रवेगं व्यहनत् प्रवृद्धश्चचार मार्गे पितुरप्रमेयः तदशराणायद तीक्ष्णशल्यान् सुभद्रिनः काञ्चनचित्रपुङ्गान् मुमोच वीर परवीरहन्ता सुषान्नतात् वज्रनिपातवेगान् सतस्य तु सयन्दन निश्वनं च मृदङ्गपेरी पडहश्वनं च विकृष्यमानस्य च कार्यमुखस्य निशम्य घोषं पुनरुत्पपात चराणामन्दरेश्वासु व्यवर्तत महाकपिः हरिदस्यामि वक्ष्यस्य मोहयन् लक्ष्यसङ्ग्रहम्।